महाराज के, ये बोलो गणेश महाराज के, गणेश महाराज के जय, जय बोलो गणेश महाराज के, जय बोलो गणेश महाराज के। भारतवर्षे भरतखण्डनन्दकारिण्यां गोदावर्याः दक्षिणेतीरे शालीवाञ्चके बहुद्धावतारे श्रीरामक्षेत्रे स्मृतमानि व्यवहारचान्द्रमानेन प्रभास्ति संवत्सराणामदीडानि मङ्गलशुभकृतानां संवत्सरे दक्षिणायिने वर्षऋतो भाद्रपदमासे शुक्लपक्ष्यस्यां नौम्यावासराः वासरस्थो रविवासरक्तायां सुमनक्षत्राशुभयोगः शुभकरणाय पङ्गुणां विशेषेण विशिष्टायामस्यां कृतो मम उपार्तास्मृतप्रकृतं श्री वार्षिकदिनायकस्वनताप्रकृतं मताः पञ्चमदिनेन प्रातःकाले तावन्त पूजाञ्च कृष्यमाणाः ध्यानावाहन षोडशोपचार पूजाञ्च कृष्यमाणाः श्रीवर्तिदिनायकस्मृताभ्यो नमः उद्वासनाङ्गभूतं निमज्जना समेता सम्मुदान् ध्यानावाहन षोडशोपचार पूजाञ्च कृष्यमाणाः श्रीवर्तिदिनायकस्वामिदेवताभ्यो नमः समिति घण्टे बन्धुवर्गाणां नानागोत्रोद्भवानां नानानवदेशाः कुटुम्बवर्गाणां च अन्तरिके मञ्चित कालं प्रार्थना चेसुकुनंते नित्यं लोककल्याणार्थं च विनायकस्वामिदेवता सम्पूर्णानुग्रहता प्राप्तर्थं ूजाच कृष्यति सङ्कल्प्यां तदङ्गत्वेनाकल्शाराधनं कृष्येन् कलशं गन्धाक्षिताप्तस्पेरभ्यश्चकल्शोपरिमूलेदत्तयतोऽहं महादेवमरुणात्तासागरात्रसप्तद्विपसुन्दरां ओम गणानां वा गणपतिं वामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणप्रदानहं हे भरत गणपतये नमः एकदन्तात्महे वक्रतुण्डाय महे तन्नो वन्दे पुरुदयादो महारणास्ते नमः विनायकस्य नमः नीराजं दर्शयामि रक्षां धारयामि नमस्कारोमि नमस्कारोमि महागणपालहारविन्द गोविन्द गोविन्द बोलो गणेश महाराज की जय।
యానికాంచ పాపాని జన్మాంతర కృతాని దాంతామృష్కంతే అదక్షిణాపదే పదే పాపోహం పాప కర్మహం. బోలో గణేష్ మహారాజ్ కే జై. బోలో గణేష్ మహారాజ్ కే జై. మహారాజ్ కే బోలో గణేష్ మహారాజ్ కే. తు పరమేశ్వర